पितामही, पितामही, किं वत्से रात्रौ सुखेन शयनं कृतवती वा? किमभूत् वत्से? वास्तविकतया भूतप्रेताः सन्ति वा? किमर्थम् एवं पृच्छसि? रात्रौ मम यत्किमपि दृश्यन्ते, केचन शब्दाः अपि श्रूयन्ते। भूतप्रेताः मम प्रकोष्ठस्य समीपे परिभ्रमन्ति एव। वस्तुतः भूतप्रेताः न सन्ति वत्से। अस्माकम् अन्तःस्थितः भयमेव भूतप्रेतादिवत् दृश्यन्ते। तत् कथम्? प्रत्येकस्मिन् मनुष्ये स्वभावद्वयं वर्तेते। एकः स्वभावः बलं ददाति, अन्यः स्वभावः भयेन दुर्बलं करोति। तव इष्टदैवं श्रीकृष्णोऽपि एतदेव उक्तवान्। दैवी सम्पद्विमोक्षाय निबन्धायासुरीमता इति। यदि त्वं यत्किमपि अत्यन्तम् इच्छसि तदेव कामनावत् मनसि आगच्छति। यदि इच्छसि न लभ्यते चेत् तदेव क्रोधः रूपेण भूत्वा भूतप्रेतादिवत् व्यवहरति। यदा त्वं प्रेम्णां भाषसे, दानं करोषि, सौहार्द्रेण भाषसे, उपकारं करोति, सा एव तव अन्तर्गता देवतावत् भवति। तर्हि दैवम् इति नाम कथं जातम्? शृणु वदिष्यामि। संस्कृतभाषायां संस्कृतशब्दाः अन्यासु भाषासु भिन्न अर्थेषु किञ्चित् परिवर्तन्ते। यथा द्वीपः दीवि, न्यायः न्यायमु, जटा जडा, कन्या कन्या, भाषा भाषा, रात्रिः रेतिरि, ज्योतिः ज्योति, तथा दैवम् एव दैववत् इति संजातम्। इदानीं वद, भूतप्रेताः कुत्र सन्ति? अस्माकम् अन्तः एव, अस्माभिः प्रयुज्यमानानां शब्दानां मध्ये एव। तर्हि दैवः? सः अपि अस्माकम् अन्तः एव वर्तते। तव प्रकोष्ठस्य पार्श्वे मया शोषितां शाटिकाम् अपि आनय। तर्हि पितामही, भूतप्रेताः न भवन्ति इति वदति वा? न वत्से, एकं वद। भूतप्रेतेभ्यः श्वेतः वस्त्राणि कः ददाति?